राम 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 गुरुरेव गतिः गुरुमेव भजे गुरुणैव अस्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो गुरुरेव गतिः गुरुमेव भजे गुरुणैव अस्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो गुरुरेव गतिः गुरुमेव भजे गुरुनैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो स्वागतं टुल् टुडेस् क्लास् आफ् लर्निङ्ग् टु चाण्ट् विष्णुसहस्रनामस्तोत्रं Um, till now, in the previous classes, we have learnt the Purva Pritika, we have learnt the Vishnu Sasanama, we have learnt to chant Vishnu Sasanama, uh, 108 slokas, and also the Thalasruti we have learnt. I guess we have two more slokas. In today's class, what we will do is um, we will do the Ucharanam and Ancharanam. I will be chanting, and um, Vidya will be. Um, doing the uh, follow the, she will do the Anucharanam. We will try to complete the entire Vishnu Sahasranamam uh, stotram today. In case if time uh, if we are not able to complete within the scheduled 60 minutes if it is few minutes extra we will try to finish that also. Um, so while chanting what you can do is you can be on mute and chant when Vidya is also chanting. When the Anucharanam is happening you can also chant along with. So, we'll try to do the complete Vishnu Sasnama Parayanam um, today. With that, we'll get started. So, um, uh, in on the screen, we will have uh, the Devanagari script uh, shown. If you want uh, other script, maybe you can open that. You can take the script uh, of uh, the language that you are comfortable with. But on the screen, we will have.

सर्वविघ्नोपशान्तये ॐ विष्णुं विष्णुम् चतुर्भुजं प्रसन्नवदनं प्रसन्नवदनन्ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरम् चैव नरोत्तमम् देवीं सरस्वतीं, सरस्वतीं व्यासं ततो जयमुदीरयेत् नारायणं नमस्कृत्य नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातन्तपोनिधिम् व्यासो वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातन्तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्म वासिष्ठाय नमो नमः व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्म वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय रूपा विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिर शान्तनवम् भाषत श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत श्रीयुधिष्ठिर उवाच किमेकन्दैव किं किंवाप्येकम् परायणम् स्तुवन्तः कङ्कमर्चन्तः प्राप्नुयुर्मानवाशुभम् शुभम् श्रीयुधिष्ठिर उवाच किमे दैव वा तल्लोके कि वाप्येकं परायणम् स्तुवन्तः कङ्कमर्चन्तः प्राप्नुयुर्मानवा शुभम् को धर्मः सर्वधर्माणाम् भवतः परमो मतः किञ्जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् को धर्मः सर्वधर्माणाम् भवतः परमो मतः किञ्चपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुम् देवदेवमनन्तम् पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः श्रीभीष्म उवाच जगत्प्रभुम् देवदेवमनन्तम् पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यम् भक्त्या पुरुषमव्ययम् ध्यायन्स्तुवन्नमस्यंश्च यजमानस्तमेव च चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन्स्तुवन्नमस्यंश्च यजमानस्तमेव च अनादिनिधनौ विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षम् स्तुवन् नित्यम् सर्वदुःखातिगो भवेत् अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं <coughs> लोकाध्यक्षम् स्तुवन् नित्यम् सर्वदुःखातिगो भवेत् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूत ्रह्मण्यम् सर्वधर्मज्ञम् लोकानां लोकनाथम् लोकनाथं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणाम् धर्मोऽधिगतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा एष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षंस्तवैरर्चेन्नरः सदा परमय्यो महत्तेजः परमय्यो महत्तपः परमय्यो महद्ब्रह्म परमयः परायणम् परमय्यो महत् तेजः परमय्यो महत्तपः परमय्यो महद्ब्रह्म परमयः परायणम् पवित्राणां पवित्रं मङ्गलानां च मङ्गलम् दैवतं दैवतानाञ्च दैवता भूतानां योऽव्ययः पिता पवित्राणाम् पवित्रैव मङ्गलानां च मङ्गलम् दैवतं दैवतानां च व्योऽव्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये यतस्सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रणय पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्ना सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकीसुतः ऋषिर्नाम्नाम् सहस्रस्य वेदव्यासो महामुनिः तथा देवो भगवान् देवकी सुतः अमृतां शूद्भवो बीजं शक्तिर्देवकिनन्दनः त्रिसामाहृदयन्तस्य शान्त्यर्थे विनियुज्यते अमृतां शूद्भवो बीजं शक्तिर्देवकिनन्दनाः त्रिसामाहृदयन्तस्य शान्त्यर्थे विनियुज्यते जिष्णुं महाविष्णुं प्रभविष्णुम् महेश्वरम् अनेकरूपदैत्यान् तन्नमामि पुरुषोत्तमम् विष्णुम् जिष्णुम् महाविष्णुम् प्रभविष्णुम् महेश्वरम् अनेकरूपदैत्याम् नमामि पुरुषोत्तमम् ओम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अनुष्टुप्छन्दः

उद्भवः क्षोभणो देव इति परमो मन्त्रः कीलकम् उद्भवः क्षोभणो देव इति परमो मन्त्रः कीलकम् की शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् शार्ङ्गधन्वागदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगः सामेतिकवचम् आनन्दम् परब्रह्मेति योनिः त्रिसामासामगः सामेतिकवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धविश्वरूप इति ध्यानम् ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामपारायणे विनियोगः श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामपारायणे विनियोगः अथ ध्यानम् अथ ध्यानम् क्षीरोदन्वत्प्रदेशे शुचि मणि विलसत् सैकते मौक्तिकानाम् माला क्लुप्तासनस्थस्फटिक मणिनिभैर्मौक्तिकैर्मण्डिताङ्गः क्षीरोदन्वत्प्रदेशे शुचि मणि विलसत् सैकते मौक्तिकानाम् माला आक्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः शङ्खपाणिर्मुकुन्दः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीदूषवशैः आनन्दीनः पुनियादरि नलिनगदा शङ्खपाणिर्मुकुन्दः भोः पादौ यस्य च नेत्रे दहनो यस्य वा स्तेयमब्धिः भूःपादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशा शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थै यस्य विश्वं विश्वम् सुरनरखगो भोगिगन्धर्वदैत्यैः चित्रं रं रम् रम्यते तन्त्रिभुवनवपुषम् विष्णुमीषं नमामि अन्तस्थै यस्य विश्वम् सुरनरखगो भोगिगन्धर्वदैत्यैः चित्रं रं रम् रम्यते तन्त्रिभुवनवपुषम् विष्णुमीषं नमामि ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम् गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनै योगिहृद्यानगम्यम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् लक्ष्मीकान्तं कमलनयनै योगिहृद्यानगम्यम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीत पुण्डरीकायताक्षम् विष्णु वन्दे सर्वलोकैकनाथम् पुण्योपेतं पुण्डरीकायताक्षम् विष्णु वन्दे सर्वलोकैकनाथम् नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभ verwishnave नमस्यमस्त भूताना मादी प्रूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभ विष्णवे सशङ्खचक्रं सकिरित कुंडलं सपीतः वस्त्रं सरजीरुहेक्षनं सहारवक्षस्थलशोभि कौस्तुभम् नमामि विष्णुं शिरसा चतुर्भुजम् स शङ्खचक्रं स किरीटकुण्डलं स पीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्थलशोभि कौस्तुभम् नमामि विष्णुं शिरसा चतुर्भुजम्

रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ विश्वस्मै नमः ॐ विश्वस्मै नमः विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च पूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता नारसिंहवपुश्रीमान् केशवः पुरुषोत्तमः योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहव पुश्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वशिवस्थाणुर्भूताधिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः सर्वः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयम्भू शम्भुरादित्यः पुष्कराक्षोमः अनादिनिधनो धाता विधाता धातुरुत्तमः स्वयम्भूशम्भुरादित्यः पुष्कराक्षो स्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषी केशः पद्मना भोमरप्रभुः विश्वकर्मा मनुस्त्वष्टास्थविष्ठस्थविरोद्ध्रुवः अप्रमेयो हृषी केशः विश्वकर्मा मनुस्त्वष्टास्थविष्ठस्थविरोद्ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धामपवित्रम् मङ्गलम् परम् अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलम् परम् ईशानः प्राणदः प्राणो ज्येष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईशानः प्राणदः प्राणो ज्येष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः नुत्तमो दुराधर्ष्यः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरे ताः प्रजाभव अहः संवत्सरोऽव्यालः प्रत्ययः सर्वदर्शनः सुरेशः शरणं शर्म विश्वरे ताः प्रजाभवः अहसंवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपि रमेयात्मा सर्वयोगविनिःसृतः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपि रमेयात्मा सर्वयोगविनःसृतः वसुर्वसुमनाः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः वसुर्वसुमनाः सत्यः समात्मा संमितः समः अमोघ पुंडरी काो वृषकर्मा वृषाकृतिद्रो बहु शिरा ब्र्युर्विश्वोनुचिश्रवा अमृत शाश्वतस्थाणुवरो महातपाः रुद्रो बहु शिराबभ्र्युर्विश्वोनुचिश्रवा अमृतशाश्वतस्थानुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदांगो वेदवित् कविः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेद वेदांगो वेदवित्कविहि वित्कवि लोकाध्यक्ष कृता कृतः चतुरात्मा चतुर्व्यूह चतुर्दंष्ट्र चतुर्भुज लोकाध्यक्ष सुराध्यक्षो कृता कृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयोजेता विश्वयोनिः पुनर्वसुः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः श्वयोनिः पुनर्वसुः उपेन्द्रो वामनःप्रांशु रमोघः शुचिरूर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वा मनःप्रांशुरमोघः शुचिरूर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुश्रीमा महाधिदृक् महाबुद्धिर्महावीर्यो महा महाशक्तिर्महाद्युतिः अनिर्देश्य वपुश्रीमानमेयात्मा महादृधृक महेश्वासो महीभर्ता श्रीनिवासः सता अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः महेश्वासो महीभर्ता श्रीनिवासः सता अनिरुद्ध सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोऽहंसः सुपर्णो भुजगोत्तमः तपः पद्मनाभः प्रजापतिः मरीचिर्दमनोऽहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस्सु तपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धिमान् स्थिरः अजो दुर्मश्चास्ता विश्रुतात्मा सुरारिहा अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणशास्ता शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिष स्रग््वीवाचस्पतिरुदारधीः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषसृग्वाचस्पतिरुदारथीः अग्रणीर्ग्रामणि श्रीमान्यायोनेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षसहस्रपात् अग्रणीर्ग्रामणि श्रीमान्यायोनेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अह संवर्तको वह्निरनिलो झरणिधरः सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः नारा। सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असङ्ख्येयोप्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदसिद्धिसाधनः असङ्ख्येयोप्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धाता सिद्धा संकल्पस सिद्धिदा सिद्धिशाधना हा वृषा ही वृषा व्रुषा भो विष्णु वृषा पर्वा वृषोदरा हा वर्धनो वर्धमानस्य विविक्तश्रुतिसागरा हा वृषा ही वृषा व्रुषा भो विष्णु श्च विविक्तश्रुतिसागरः सुभुजोदुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः सुभुजोदुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपशिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युति ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्त्रश्चन्द्रां शूर्भास्कर द्युतिः अमृतां शूद्भवो जगतः सेतुः सत्यधर्मपराक्रमः अमृतां शूद्भवो भानुशबिन्दुस्सुरेश्वरः औषधं जगतस्येतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नः कामः कामप्रदः प्रभुः भूतभव्य पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः व्यक्तरूपश्च सहस्रजिदनन्तजित् युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टशिष्टेष्ठिखण्डी न हुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः इष्टो विशिष्टशिष्टेष्टशिखण्डीनहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्ववाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः धिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्द धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः स्कन्द स्कन्दधरोधुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारर्जनेश्वरः अनुकूलशतावर्तः पद्मीपद्मनिभेक्षणः अशोकस्तारणस्तारशूरश्शौरिर्जनेश्वरः नुकूलशतावर्तः पद्मीपद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्द्धिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः अतुलः शरभो भीमः समयज्ञोह सर्वलक्षणलक्षण्यो लक्ष्मीवान्समितिञ्जयः विक्षरोरोहितो मार्गो हेतुर्दामोदरः सह महीधरो महाभागो वेगवानमिताशनः विक्षरोरोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः उद्भवः गहनो गुहः व्यवसायो व्यवस्थानसंस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टस्तुष्ठः पुणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टस्तुष्टः पुष्टः शुभे क्षणः रामो विरामो विरजो मार्गो नेयोनयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः रामो विरामो विरजो मार्गो नेयोनयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः िरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठीपरिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः ऋतुः सुदर्शनः कालः परमेष्ठीपरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्यो नर्थो महाकोशो महाभोगो महाधनः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठोर्भूर्धर्मयूपो महामघः नक्षत्रनेमिर्नक्षत्रिक्षमः क्षामः महा क्षा समीहनः अनिर्विण्णस्थविष्ठोभूर्मयूपो महामखः

सर्वदर्शी विमुक्तात्मा सर्वज्ञो सर्वज्ञोत्तम्रतःखः सूक्ष्मःषः सुखदः सुहृत् मनोहरोजितक्रोधो वीरबाहुर्विदारणः सुव्रतस् सुमुखः सूक्ष्म सुघोषः सुखदः सुहृत् मनोहरो जीरबाहुर्विदारवशोऽव्यापी नैकात्मा नैकर्म कृते वत्सरोवत्स लो वत्सी रत्नगर्भोधनेश्वरः स्वापनस्ववशो व्यापी नैकात्मा नैकर्म कृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुब्धर्म कृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रां कृतलक्षणः धर्मगुग्धर्म कृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रां कृतलक्षणः गभस्तिनेमिस्सत्त्वस्थः सिंहो भूतमहेश्वर आदिदेवो महादेवो देवेशो देवभृद्गुरुः गभस्तिनेमिस्सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरोगोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः उत्तरो गो गोपतिर्गोक्ताज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोऽमृतपः सोमः पुरुजित्पुरुषत्तमः विनयोजयः सत्यसन्धो दाशार्हः सात्वताम् पतिः ोमृतपः सोमः पुरुजित्पुरु सत्तमः विनयो सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दोऽमितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिषयोऽन्तकः जीवो विनयिता साक्षी मुकुन्दोऽमितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिषयोऽन्तकः अजो महार्हस्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मातृविक्रमः हार्हस्वाभाव्योजितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृते महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः महावराहो गोविन्द सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधा कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः वेधा कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दीवनमालीहलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः भगवान्भग आनन्दी वनमालीहलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्ड परशुर् दारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः सुधन्वाखण्ड परशुर् दारुणो द्रविणप्रदः दिवस्पृक् वाचस्पतिरयो निजः रिसामा सामगस्सामनिर्वाणम् भेषजम्भिषक् सन्न्यासकृच्छमशान्तो निष्ठा शान्तिः परायणम् त्रिसामासामगस्सामनिर्वाणं भेषजम्भिषक संन्यासकृच्छमश्शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः शुभाङ्गशान्तिदस्रष्टा कुमुदः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्तः क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास वरः निवर्ति निवृत्तात्मा संक्षेप्ता संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीनिवास श्रीपतिः श्रीमतांवरः श्रीदश्रीश्रीनिवास श्रीनिधि श्रीविभावनः श्री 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 श्रीधर श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः श्रीदश्रीश्रीनिवासश्रीनिधि श्रीविभावनः श्रीधर श्री नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्नसंशयः स्वक्षस्वंगशतानंदो नंदर जोतर गणेश विजितात्मा विधेयात्मा सत्कीर तिष्ठिन्न उदीर्ण उदिर न सर्वतस्चक्षुरानीशश्चाश्वतस्थिरा ह भूषयो भूषनो भूतर विशोकशोकनाशना उदीर्णः भूषयो भूषणो भूतिर्विशोकः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धोऽप्रतिरतः प्रद्युम्नोमितविक्रमः अर्चुष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम् नोमित विक्रमः कालनेमिनि हावीरशौरिशूरजनेश्वरः हा। त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कालनेमिनि वीरशौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देश्यव वपुर्विष्णुर्वीरोनन्तो धनञ्जयः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देश्य धनञ्जयः ब्रह्मण्यो ब्रह्म कृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः ब्रह्मण्यो ब्रह्म ब्रह्मा ब्रह्म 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 ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरैता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः मनो जवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिस्सत्कृतिस्सत्तासद्भूतिस्सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः सद्गतिस्सत्कृतिस्सत्ता सद्भूतिस्सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुनः भूता वासो वासुदेवः वासु नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथ पराजितः भूता वासो वासुदेवः सर्वा सुनिलयो नलः दर्पहा दर्पदो दृप्तो दुर्धरो था पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिश्शता नः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशतानः <laughs> <laughs> एको नैकः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः एको नैकः सवः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी विषमशून्यो घृताशीरचलश्चलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरहाविषमशून्यो घृता शीरचलश्चलः अमानीमानदोमान्यो लोकः स्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधा धराधरः मानीमानदो मान्यो लोकस्वामी त्रिलोकधृक् मेधा मेधजो धन्यो सत्यमेधाधराधरः तेजोवृषोद्युतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैक गदाग्रजः तेजो वृषोद्युतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैक गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर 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 चतुर्भावश्चतुर्वेद चतुर्मूर्तिर्बाश्चतुहशति चतुरात्मा चतुर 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 चुर्भाद चतुर विदा समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गस्तु तन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजस शृङ्गी जयन्तः सर्वविजयी उद्भवसुन्दरसुन्दो सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजस जयन्तः सर्वविद्य सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाश्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृतांशोऽमृतवपुस् सर्वज्ञः सर्वतोमुखः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृतांशोऽमृतवपुस् सर्वज्ञः सर्वतोमुखः सुलभूरतः सिद्ध शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरोष्वत्थश्चाणूरान्ध्रनिषूदनः सुलभुव्रतःसिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरोश्वत्थश्चाणूरान्ध्रनिषूदनः सहस्रार्चिस्सप्त जिह्वस्सप्तैधाः सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः सहस्रार्चः सप्त जिह्वास् सप्तैधाः सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अनुर्बृहत् कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः अनुर्बृहत् गुणभृन् निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियमो यमः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्तानियमो यमः तत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः अभि प्रायव प्रियार्होर्हत् सत्यधर्मपरायणः प्रीतिवर्वन्हा <coughs> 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 विहायस अगतिर्योति सुरुचिर्ःत्भुग्वि भुहु रविर्विरोचन सूर्यस सवितार विहाय स गतिर्ज्योतिः सुचिर्हुत भुग्विभुः रविर्विलोचन सूर्यः सविता रविलोचनः अनन्तो भुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदा मर्षि लोकाधिष्ठानमद्भुतः हुत भुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदा मी लोकाधिष्ठानमद्भुतः सनात्सनातनतमःकपिलः कपिरव्ययः स्वस्ति दः स्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः पिलः कपिलव्यस्ते दस्वस्ति कृत्स्वस्ते स्वस्ति स्वस्ते, स्वस्ते दक्षिणः अरौद्रः कुण्डली चक्रीविक्रम्योर्जितशासनः शब्दातिगः शब्दसह शिशिरः शर्वरीकरः अरौद्रः कुण्डलीचक्री विक्रम्योर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणां वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः क्रूरः पेशलो दक्षो दक्षिणः क्षमिणांवरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरहारक्षणः सन्तो जीवनः पर्यवस्थितः तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरहारक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापह चतुरश्रोगभीरात्मा विदिशो व्यादिशो दिशः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापह चतुरश्रोगभीरात्मा विदिशो व्यादिशो दिशः अनाधिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन जन्माधिर्भीमो भीमपराक्रमः अनादिर्भूर्भुवो लक्ष्मी सुभीरो रुचिराङ्गदः जननो जन जन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वग सत्पथाचारः प्राणदः प्रणवः पणः आधारनिलयोधाता पुष्पः सः प्रजागरः ऊर्ध्वग सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः लयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युचरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः भूर्भुवस्वस्तरुस्तार सविता प्रपितामहा यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृद्यज्ञभुज्ञसाधनः यज्ञान्तकृद्यज्ञ गुह्यमन्नमन्नाद एव च यज्ञभृद्यज्ञकृद्यज्ञे यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिस्वयंजातो वैखानः सामगायनः देवकीनन्दनस्रष्टाक्षितीशः पापनाशनः आत्मयो नः स्वयं जातो वैखानः सामगायनः देवकीनन्दनस्रष्टाक्षितीशः पापनाशनः शङ्खभिर्नन्दकी गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः

क्रीचनन्दकी च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमालिगदीशार्ङ्गे शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदीशार्ङ्गी शङ्खीचक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदीशार्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवो भिरक्षतु श्रीवासु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा दुःखभाग् भवेत् काले वर्षतु पर्जन्यः पृथिवीसस्य शालिनी देशो यमशो भरहितः ब्राह्मणाः समतु निर्भयाः स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण मही महेशाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताह सुखिनो भवन्तु लोकाः समस्ताह सुखिनो भवन्तु लोकाः समस्ताह सुखिनो भवन्तु You know, today we took about um, twenty minutes more. Uh, still, we were not able to do the Phala Shruti. In the next class, we will do the Phala Shruti um, also, um, and then we will continue with the two slokas and further um, concluding slokas. That is what we will do in the uh, next few classes, um, and then maybe in the next class we will uh, announce um, when will be the assessment, etc. Um, sorry for taking more time today.